सर्वेषाम् उपकाराय इतः औषधि प्रेषणं कृतं तथा यथा पुराण काले संजीवी पर्वत विषये सूयते तथा भारत देशेन जनोपकारः कृतः। यदि भारतस्य वृद्धिः भवति, भारतस्य विकासः भवति, संस्कृत भाषायाः विकासः यदि भवति, तदा प्रांतीय भाषाणामपि विकासः स्वतः भविष्यति। यथा नदी प्रवाहेन कूपेपि जलवृद्धिः भवति, तथा संस्कृत भाषा प्रचारेण प्रांतीय भाषाणामपि विकासः भविष्यत्येव। स्मात् शास्त्राणामपि प्रचारः भवितव्यः। ये ये छात्राः विश्वासेन आगताः तेषामपि उद्योगप्राप्तिः, अनन्तरमपि संस्कृतभाषायां संशोधनकार्यादिकमपि कृत्वा